न खं नेन्द्रियं वा न तेषां समूहः अनैकान्तिकत्वात् सुषुप्त्येकसिद्धः तदेको वसिष्ठः शिवः केवलोऽहम्। तस्मात् निर्धर्मकस्य अपि आत्मनः अविद्यया अंतःकरणतादात्म्याध्यासात् तद्धर्मकर्तृत्व भोक्तृत्वाद्यध्यास उपपद्यते। तस्मात् इत्युक्ते अध्यासे दोषाभावात् इत्यभिप्रायः। पूर्वोक्तरीत्या आत्मानात्मनोः इतरेतराध्यासे कोऽपि दोषः नास्ति, अध्यासः संभवति। तस्मात् निर्धर्मकस्यापि आत्मनः यद्यपि आत्मनः स्वरूपं निर्धर्मकम्, आत्मनः स्वरूपे कोऽपि धर्मः नास्ति, कोऽपि गुणः नास्ति, कर्तृत्वं वा भोक्तृत्वं वा संसारित्वं वा आत्मनः स्वरूपे न भवति। तथा अपि अविद्यया अंतःकरणतादात्म्याध्यासात्, अविद्यया अंतःकरणेन सह आत्मनः तादात्म्याध्यासो भवति। तस्मात् तद्धर्म कर्तृत्व भोक्तृत्वाद्यध्यासः उपपद्यते। अंतःकरणेन सह आत्मनः तादात्म्याध्यासात् अंतःकरण धर्मभूतानां कर्तृत्वादीनाम् आत्मनि अध्यासो भवति इत्येतत् सुतराम् उपपद्यते। तत्र कोऽपि दोषः नास्ति। यद्यपि स्वरूपतः आत्मनि कर्तृत्वादिकं नास्ति, तथापि अंतःकरणेन सह तादात्म्याध्यासहेतोः आत्मनि कर्तृत्वादिकं प्रतीयते। तस्मात् अहं कर्ता अहं भोक्ता इत्यादयः अस्माकम् अनुभवाः अविद्यावशात् भवन्ति इत्येतदुपपद्यते। इदानीं पूर्वपक्षी पृच्छति, ननु त्वन्मते अनिर्वचनीयख्यात्यभ्युपगमात् ये कर्तृत्वादयः अंतःकरणधर्माः आत्मनि अध्यस्यन्ते ते अनिर्वचनीयाः तत्र उत्पद्यन्ते इति वाच्यम्। तथा च व्यावहारिक प्रातीतिक भेदेन कर्तृत्व भोक्तृत्वादीनां द्वेधा अवभासः स्यात् इति पूर्वपक्षिणः आक्षेपः। अस्य आक्षेपस्य
अवगमार्थम् एतत् सम्बद्धं किञ्चित् अन्यद् वक्तव्यं भवति। अध्यासः कथं भवति इत्यत्र वादिनाम् अनेकानि मतानि सन्ति। तानि मतानि एव ख्यातयः इति प्रसिद्धाः सन्ति। ख्यातिः प्रायः प्रमुखतः पञ्चख्यातयः उच्यन्ते। आत्मख्यातिः, असत्ख्यातिः, अख्यातिः, अन्यथाख्यातिः तथा अनिर्वचनीयख्यातिः इति पञ्चख्यातयः प्रसिद्धाः सन्ति। इदानीं सर्वाः अपि ख्यातयः न विचार्यन्ते, तस्य इदानीम् अवकाशः नास्ति। किन्तु अत्र यावदावश्यकं तावदुच्यते। नैयायिकानां वा वैशेषिकाणां वा मतं वर्तते अन्यथाख्यातिः इति। अन्यथाख्यातिः इत्युक्ते शुक्तौ यद्रजतं प्रतीयते तद्रजतं कथं प्रतीयते इति पृष्टे सति वैशेषिकः किं वदति इति चेत् यद्रजतम् अत्र शुक्तौ प्रतीयते वस्तुगत्या तद्रजतम् अत्र नास्ति। रजतं शुक्तौ नास्ति, किन्तु अन्यत्र क्वचित् इदमेव रजतम् अस्ति। अत्र प्रतीयमानमेव रजतम् अन्यत्र क्वचिदस्ति। कुत्र अस्ति इति चेत् आपणे स्यात्। आपणे वर्तते। आपणे वर्तमानं रजतम् अत्र शुक्तौ भाति। तत्र वर्तमानमेव रजतम् अत्र भाति। इति नैयायिकाः वदन्ति। इयमेव अन्यथाख्यातिरित्युच्यते। अन्यथाख्यातिः इत्युक्ते अन्यत्र वर्तमानस्य रजतादेर्विषयस्य अन्यत्र ख्यातिः। अन्यत्र आपणे वर्तमानस्य रजतस्य अन्यत्र शुक्तौ प्रतीतिः। ख्यातिः इत्युक्ते प्रतीतिः। अन्यथाख्यातिः इत्युच्यते। एवं नैयायिकाः अध्यासं विवृण्वन्ति। किन्तु अस्माकं मतम् एवं नास्ति। वयं नैयायिकानां मतं न अङ्गीकुर्मः, अन्यथाख्यातिमतं न अङ्गीकुर्मः। अस्माकं मतं वर्तते अनिर्वचनीयख्यातिः इति। अनिर्वचनीयख्यातिः इत्युक्ते अत्र शुक्तौ यद्रजतं भाति
तत् अन्यत्र आपणे वर्तमानं रजतं न। आपणे वर्तमानं रजतम् अत्र न भाति। तर्हि अत्र किं रजतं भाति इति चेत् वयं वदामः अत्र शुक्तौ अनिर्वचनीयं रजतम् उत्पद्यते इति। यदा वयं रजतं पश्यामः तदा तत्र शुक्तौ वर्तमानं यद् अज्ञानम् अस्ति तस्मात् अनिर्वचनीयं किञ्चित् रजतम् उत्पद्यते। अनिर्वचनीयं प्रातिभासिकं रजतम् शुक्तौ उत्पद्यते। तदेव रजतं वयं पश्यामः, वयम् अनुभवामः। यद् रजतं वयं पश्यामः तत् सदसद्भ्याम् अनिर्वचनीयं भवति इति वयं वेदान्तिनः अध्यासे अनिर्वचनीयस्य विषयस्य उत्पत्तिं वदामः। इयमेव अनिर्वचनीयख्यातिः इत्युच्यते। वैशेषिकाणां मतम् अस्माद् मतात् कथं भिन्नम् इति चेत् तेषां मते अनिर्वचनीयं रजतं न उत्पद्यते। अत्र रजतं नास्ति एव, अन्यत्र वर्तमानम् एव रजतम् अत्र दृश्यते इति ते वदन्ति। किन्तु वयं वदामः अन्यत्र वर्तमानं रजतम् अत्र कथं द्रष्टुं शक्यते, तत्तु न सम्भवति। अत्र यद्दृश्यते तत्तु अत्रैव वर्तमानं रजतं, किन्तु तद् रजतं प्रातिभासिकं भवति, अनिर्वचनीयं भवति इत्यस्मन्मतम्। एवं नैयायिकानाम् अन्यथाख्यातिः अस्माकम् अनिर्वचनीयख्यातिः इति अस्माकं मतयोः भेदो वर्तते। इदमेव आश्रित्य पूर्वपक्षी आक्षिपति। पूर्वपक्षी वदति इदानीं भवता किमुक्तम्, आत्मानात्मनोः तादात्म्याध्यासः भवति, आत्मनः अंतःकरणस्य च तादात्म्याध्यासो भवति। नाम आत्मनि अंतःकरणम् अध्यस्तं भवति। तस्मात् अंतःकरणे यत् कर्तृत्वं वर्तते तत् कर्तृत्वम् आत्मनि प्रतीयते इति सिद्धान्तिना इदानीम् उक्तम्। एतदेव स्वीकृत्य पूर्वपक्षी वदति यदि भवन्मते अंतःकरणे वर्तमानम् एव कर्तृत्वम् आत्मनि प्रतीयते इत्युच्यते, तर्हि भवता अपि अन्यथाख्यातिः स्वीकृता भवति। अवगतं खलु? यथा नैयायिकाः किं वदन्ति, आपणे वर्तमानं रजतं शुक्तौ भाति। तथैव पूर्वपक्षी वदति तथैव भवान् वेदान्ती अपि किं वदति, इदानीम् अंतःकरणे वर्तमानं कर्तृत्वम् आत्मनि प्रतीयते इति यदि भवान् वदति तर्हि भवता अपि नैयायिकानां मतम् अभ्युपगतं भवति।
अन्यथाख्यातिरभ्युपगता भवति। एकत्र वर्तमानं कर्तृत्वम् अन्यत्र भाति इति। तत्परिहारार्थम् अन्यथाख्यातेः परिहारार्थम् अनिर्वचनीयख्यातेः सिद्ध्यर्थं च भवता किं वक्तव्यं भवति? आत्मनि यत् कर्तृत्वं भाति तत् अंतःकरणगतं कर्तृत्वं न। आत्मनि एव अनिर्वचनीयं किंचित् कर्तृत्वम् उत्पद्यते। आत्मनि एव नाम आत्माश्रयम् एव किंचित् अन्यत् कर्तृत्वम् उत्पद्यते। अंतःकरणगतं यत् कर्तृत्वम् अस्ति तद्भिन्नम् अपरं कर्तृत्वम् आत्मनि उत्पद्यते। तदेव आत्मनि प्रतीयते इति वेदांतिना वक्तव्यं भवति। तदा एव अनिर्वचनीयख्यातिः इति वेदांतिनां मतं सिद्ध्यति। यदि वेदांतिना अपि अंतःकरणे वर्तमानम् एव कर्तृत्वम् आत्मनि प्रतीयते इति स्वीक्रियते तर्हि तत्र अन्यथाख्याति प्रसंगः भवति इति पूर्वपक्षिणः आक्षेपः। दृश्यतां ननु त्वन्मते, त्वन्मते इत्युक्ते सिद्धान्तिनः मते, वेदान्तिनः मते अनिर्वचनीयख्यात्यभ्युपगमात्। वेदांती अनिर्वचनीयख्यातिम् अभ्युपगच्छति न तु अन्यथाख्याति। वयम् अन्यथाख्यातिं न अभ्युपगच्छामः। अनिर्वचनीयख्यात्यभ्युपगमात् ये कर्तृत्वादयः अंतःकरणधर्माः आत्मनि अध्यस्यन्ते। अंतःकरणधर्माः कर्तृत्वादयः आत्मनि अध्यस्यन्ते इत्युच्यते चेत् ते अनिर्वचनीयाः तत्र उत्पद्यन्ते इति वाच्यम्। ते नाम कर्तृत्वादिधर्माः अनिर्वचनीयाः प्रातिभासिकाः तत्र तत्र इत्युक्ते आत्मनि उत्पद्यन्ते इति वाच्यं भवति। नाम कर्तृत्वादीनाम् आत्मनि अध्यासः इत्युक्ते अंतःकरणे यत् कर्तृत्वादिकम् अस्ति तद्भिन्नं कर्तृत्वादिकम् आत्मनि उत्पद्यते इति अनिर्वचनीयख्यातिवादिना वक्तव्यं भवति। यदि एवं न करोति, यदि वेदांती वदति अंतःकरणे वर्तमानम् एव कर्तृत्वादिकम् आत्मनि भाति इति यदि वेदांती वदति तर्हि वेदांतिना अन्यथाख्यातिरभ्युपगता भवति इत्यापत्तिः। तथा च नाम यदि अंतःकरणे एकं कर्तृत्वम् अस्ति, अंतःकरणे वर्तमानं कर्तृत्वं व्यावहारिकं कर्तृत्वं, ततः परं तदध्यासवशात् आत्मनि अपि एकं कर्तृत्वम् अनिर्वचनीयम् उत्पन्नम्। तत्कर्तृत्वं प्रातिभासिकं भवति इति एकं व्यावहारिकं कर्तृत्वम् अंतःकरणगतम्, अपरं प्रातिभासिकं कर्तृत्वम् आत्मगतम् इति सिद्धान्तिना
कर्तृत्वद्वयं स्वीकार्यं भवति, भवता कर्तृत्वद्वयं स्वीकार्यं भवति इति पूर्वपक्षी वदति। तथा च व्यावहारिक प्रातिभाषिक भेदेन, नाम एकं व्यावहारिकम् अपरं प्रातिभाषिकम् इति कर्तृत्वभोक्तृत्वादीनां सर्वेषाम् अंतःकरणधर्माणां द्वेधा अवभासः स्यात्। द्वेधा अवभासो भवेत्। एकं कर्तृत्वं व्यावहारिकम् अपरं प्रातिभाषिकम् इति कर्तृत्वद्वयस्य भानं स्यात्, प्रतीतिः स्यात्। किन्तु एवम् अस्माकम् अनुभवो नास्ति इति पूर्वपक्षी वदति। अत्र कः दोषः इत्युक्ते, यदि अंतःकरणगतम् एव कर्तृत्वम् आत्मनि प्रतीयते इत्युच्यते तर्हि अन्यथाख्याति प्रसंगः। यदि तत् परिहारार्थम् आत्मनि अन्यत् कर्तृत्वम् अभ्युपगम्यते, प्रातिभाषिकं कर्तृत्वम् अभ्युपगम्यते चेत् कर्तृत्वद्वयस्य भानप्रसंगः इति उभयथापि दोषः भवति इति पूर्वपक्षिणः मतम्। एकमेव कर्तृत्वं स्वीक्रियते चेत् सिद्धांत विरुद्धः अन्यथाख्याति प्रसंगः। कर्तृत्वद्वयं स्वीक्रियते चेत् कर्तृत्वद्वयस्य भानप्रसंगः। तस्मात् अनुभव विरोधः। यदि कर्तृत्वद्वयं स्वीक्रियते तर्हि अनुभव विरोधः स्यात्। अस्माकं तु एकमेव कर्तृत्वादिकम् अनुभूयते इति। एवं पूर्वपक्षिणः आक्षेपः। इदानीं तस्य समाधानमुच्यते। न स्यात् तादात्म्याभिमानेनाविवेकात्। सिद्धांती ब्रूते न स्यात्। न स्यादित्युक्ते कर्तृत्वद्वयस्य भानं न स्यादित्यर्थः। इदानीं सिद्धांतिना कर्तृत्वद्वयम् अभ्युपेत्य उच्यते। सिद्धांती ब्रूते अस्तु, अन्यथाख्यातिवाद प्रसंग परिहारार्थं वयम् आत्मनि कर्तृत्वान्तरोत्पत्तिं स्वीकुर्मः। अंतःकरणे यत् कर्तृत्वं वर्तते तद्भिन्नम् अपरं कर्तृत्वं प्रातिभाषिकम् अनिर्वचनीयम् आत्मनि उत्पद्यते इति वयम् अंगीकुर्मः। एवं चेदपि कर्तृत्वद्वयस्य भानं न स्यात्। कर्तृत्वद्वयम् अस्ति चेदपि कर्तृत्वद्वयस्य भानं न भवति। कुतो न भवति? कुतः इति चेत् आत्मान्तःकरणयोः तादात्म्याध्यासवशात् तद्धर्माणाम् अपि तादात्म्याध्यासः भवति। एवं सति तत्र आत्मगतं कर्तृत्वम् इदम् अंतःकरणगतं कर्तृत्वम् इदम् इति विवेकः न भवति।
यद्यपि कर्तृत्वद्वयं वर्तते तथापि एकम् एव कर्तृत्वम् इव भाति, एकम् इव भाति अविवेकवशात् इत्यभिप्रायः। यथा द्वौ पुरुषौ समीपतः तिष्ठतः तयोः छाया एकत्र एव पतति, एवं चेत् छाया द्वयोः अपि छाये युगपत् एकस्मिन्नेव स्थाने पततः इति चेत् तत्र इयम् अस्य छाया इयम् अस्य छाया इति विवेको न भवति, एका एव छाया इव प्रतीयते। तथैव अत्रापि किं भवति इति चेत् आत्मनि वर्तमानं कर्तृत्वम् अन्तःकरणे वर्तमानं कर्तृत्वम् उभयोः अपि अविवेकः अस्ति। अविवेकवशात् द्वयोः कर्तृत्वयोः भानं न भवति इत्यभिप्रायः। न स्यात् कुतो न स्यादिति चेत् तादात्म्याभिमानेन आत्मानात्मनोः आत्म अन्तःकरणयोः तादात्म्याभिमान हेतोः तद्धर्माणाम् अपि अविवेकः अस्ति। अविवेकात् उभयोरपि अविवेकः अस्ति। नाम यद्यपि धर्मद्वयं वर्तते तथापि एकम् इव भाति, एकवद् भाति इत्यभिप्रायः। तस्मादेव कर्तृत्वद्वयस्य भानं न भवति, कर्तृत्वद्वयस्य प्रतीतिर्न भवति इत्यभिप्रायः। इदं अपरस्य कर्तृत्वादिकस्य उत्पत्तिम् अभ्युपेत्य इदमुक्तम्। इतः अग्रे कर्तृत्वान्तरं न उत्पद्यते इति अभ्युपेत्य अपरं समाधानं दीयते। सकलधर्मविशिष्टस्य एव अन्तःकरणस्य आत्मनि अध्यस्तत्वेन द्वयाभावाद्वा वा इत्युक्ते अस्यैव अन्यत् समाधानम्। एवमपि समाधानं वक्तुं शक्यते। कथं? यद्यपि अस्माभिः अनिर्वचनीयख्यातिरेव अभ्युपेयते तथापि अत्र आत्मनि यदा कर्तृत्वादीनाम् अध्यासो भवति तदा किं भवति इत्युक्ते तत्र आत्मनि अन्तःकरणस्य अध्यासो भवति। यदा अन्तःकरणस्य अध्यासो भवति तदा तेन सह एव कर्तृत्वादीनामप्यध्यासो भवति। नाम कर्तृत्वविशिष्टस्य अन्तःकरणस्य युगपदेव अध्यासो भवति इत्यभिप्रायः। इत्युक्ते अत्र कर्तृत्वादीनाम् आत्मनि पृथग् अध्यासो न भवति। पूर्वं यत् समाधानमुक्तं तत्र किं स्वीकृतम् इति चेत् आत्मनि आदौ अन्तःकरणस्य अध्यासो भवति इति एकः अध्यासः। ततः परम् अन्तःकरणे वर्तमानस्य कर्तृत्वस्य पृथक्तया आत्मनि अध्यासो भवति इति अपरः अध्यासः। एवं भिन्नम् अध्यासं स्वीकृत्य पूर्वं समाधानम् उक्तमासीत्। नाम आदौ अन्तःकरणस्य अध्यासः, ततः परम् अन्तःकरणधर्माणां प्रत्येकं
पृथक्तया अध्यासः इति पृथक् अध्यासान् स्वीकृत्य पूर्वं समाधानमुक्तमासीत्। किन्तु अत्र तथा नास्ति। अत्र सिद्धान्ती वदति युगपदेव कर्तृत्वादिधर्मविशिष्टस्य अंतःकरणस्य आत्मनि अध्यासः। नाम एकः एव अध्यासो भवति। तत्र पृथक्तया कर्तृत्वादीनाम् अध्यासः नास्ति इत्यभिप्रेत्य समाधानमुच्यते। सकलधर्मविशिष्टस्य एव अंतःकरणस्य नाम कर्तृत्वादिधर्मविशिष्टस्य अंतःकरणस्य आत्मनि अध्यस्तत्वेन आत्मनि अध्यासो भवति। तस्मात् तत्र द्वयाभावात् नाम तत्र पृथक्तया कर्तृत्वादीनाम् अध्यासः नास्ति। तस्मात् आत्मनि अन्यत् कर्तृत्वम् अंतःकरणे अन्यत् कर्तृत्वम् इति कर्तृत्वद्वयस्य प्रसक्तिः नास्ति। द्वयाभावात् तस्मात् आत्मनि पृथक् कर्तृत्वं न भाति। अंतःकरणे विद्यमानमेव कर्तृत्वम् आत्मनि अपि भाति। इति अपरं समाधानं। नाम कर्तृत्वविशिष्टस्य एव अंतःकरणस्य आत्मनि अध्यासो इत्येकमेव एक एव अध्यासः स्वीक्रियते। तस्मात् एकस्य आत्मनः इदं समाहितं पूर्वपक्षिणः आक्षेपः समाहितो भवति। अत्र इदानीम् अग्रे पश्यामः। तस्मात् एकस्य आत्मनः उपाधिभेदेन प्रमात्रादिव्यवस्थोपपत्तेः न सौगतमतापत्तिः न वा विरोधः। इदानीं मानमेयादि प्रतिकर्म व्यवस्था उपसंह्रियते। तस्मात् पूर्वोक्त हेतुभ्यः एकस्य आत्मनः यद्य एकः आत्मा अस्ति, एकस्य एव आत्मनः उपाधिभेदेन उपाधिभेदहेतोः प्रमात्रादिव्यवस्थोपपत्तेः सः एकः एव आत्मा प्रमाता प्रमेयं प्रमाणम् एतत् सर्वं भवति। सर्वे अपि भेदाः एकस्मिन्नेव आत्मनि कल्पिताः भवन्ति। तस्मात् न सौगतमतापत्तिः सौगतः इत्युक्ते बुद्धः। सुगतः इति बुद्धस्य नाम सुगतः इति। सुगतस्य अनुयायिनः सौगताः इत्युच्यन्ते, नाम बौद्धाः इत्यर्थः। सौगतमतापत्तिः नाम बौद्धमतापत्तिः। बौद्धमतम् इत्युक्ते शून्यवादः वा क्षणिकविज्ञानवादः वा न भवति इत्यर्थः। कुतः तेषां मते एकः आत्मा नास्ति, अस्माकं मते एकः आत्मा अस्ति। अस्माभिः एकः सद्रूपः आत्मा स्वीक्रियते, अभ्युपगम्यते। तस्मात् सौगतमतापत्तिर्नास्ति। न वा विरोधः, विरोधः नास्ति इत्युक्ते
प्रमाणांतर विरोधः नास्ति, प्रत्यक्षादि प्रमाण विरोधः नास्ति। यदि आत्मा एकः एव अस्ति तर्हि कथं प्रमात्रादि अनुभवो भवति इति कश्चन पृच्छति चेत् तत्र विरोधः नास्ति इत्येतत् अस्माभिः प्रदर्शितम्। इदानीम् एतावत्पर्यन्तम् वेदांत तात्पर्य सिद्ध्यर्थं काचन व्यवस्थाः प्रदर्शिताः सन्ति। अन्याः अपि व्यवस्थाः अग्रे प्रदर्श्यन्ते। इतः अन्याः अपि काचन व्यवस्थाः अपेक्षिताः सन्ति। कस्यचित् अन्ये अपि संशयाः भवितुमर्हन्ति। तेषां समाधानार्थम् अन्याः अपि व्यवस्थाः अपेक्षिता भवन्ति। ताः अन्याः अपि व्यवस्थाः स्पष्टतरम् उपरिष्टात् उपपादयिष्यन्ते। अन्याः अपि व्यवस्थाः याः अस्मन्मतसिद्ध्यर्थम् अपेक्षिताः सन्ति ताः स्पष्टतरम् उपरिष्टात् नाम अग्रे ग्रन्थे एव उपपादयिष्यन्ते। ताः अपि व्यवस्थाः उपपादयिष्यन्ते, प्रतिपादयिष्यन्ते। तस्मात् इदानीं श्लोकव्याख्यानम् उपसंहरति। प्रथमस्य श्लोकस्य व्याख्यानम् आचार्यः इदानीम् उपसंहरति। तस्मात् ज्ञानरूपस्य आत्मनः सुषुप्तौ अव्यभिचारित्वात् देहेन्द्रियादीनां च व्यभिचारित्वात् दृश्यत्वाच्च तत्र तत्र आत्मबुद्धिः तेषां वादिनां भ्रान्तिः इति औपनिषदं मतं प्रामाणिकम् इति सिद्धम्। तस्मात् नाम एतावति व्याख्याने उक्तैः हेतुभिः किं सिद्ध्यति? ज्ञानस्वरूपस्य आत्मनः, चित्स्वरूपस्य आत्मनः सुषुप्तौ अव्यभिचारित्वात्, सुषुप्तौ अपि आत्मा न व्यभिचरति। नाम आत्मा तथैव तिष्ठति। यः आत्मा जाग्रत्स्वप्नयोः वर्तते स एव आत्मा सुषुप्तौ अपि तथैवास्ति। आत्मनि कोऽपि भेदो नास्ति। इत्युक्ते आत्मा अव्यभिचरितः सन् सुषुप्तौ अपि तिष्ठति। किन्तु देहेन्द्रियादीनां सुषुप्तौ व्यभिचारो भवति। नाम देहेन्द्रियादयः सुषुप्तौ न दृश्यन्ते। इत्युक्ते तेषां सुषुप्तौ व्यभिचारो भवति इत्यर्थः। अदर्शनं भवति इत्यर्थः। व्यभिचारित्वात्, सुषुप्तौ अव्यभिचारित्वात्, देहेन्द्रियादीनां च व्यभिचारित्वात्, देहेन्द्रियादयः सुषुप्तौ व्यभिचरन्ति। व्यभिचरन्ति इत्युक्ते दूरे गच्छन्ति, अदृश्यतां गच्छन्ति, अदृश्याः भवन्ति, नश्यन्ति, लीयन्ते इत्यभिप्रायः। दृश्यत्वाच्च एकः हेतुः सुषुप्तौ व्यभिचारित्वादिति एकः हेतुः। अपरः हेतुः दृश्यत्वादिति।
दृश्यत्वाच्च एतयोः हेतु हेतु एताभ्यां हेतुभ्यां किं सिद्ध्यति देहेन्द्रियादीनाम् अनात्मत्वं सिद्ध्यति चैतन्यस्य आत्मत्वम् अपि सिद्ध्यति तत्र तत्र आत्मबुद्धिस्तेषां वादिनां तेषां वादिनां नाम बहूनाम् अन्येषां वादिनां चार्वाकादीनां तत्र तत्र आत्मबुद्धिः नाम देहादौ देहादिषु तेषाम् आत्मबुद्धिः कस्यचित् देहे आत्मबुद्धिरस्ति कस्यचित् इन्द्रियेषु आत्मबुद्धिरस्ति कस्यचित् प्राणेषु आत्मबुद्धिरस्ति एवम् अन्येषां वादिनां तत्र तत्र आत्मबुद्धिरस्ति इयम् आत्मबुद्धिः भ्रान्तिः अज्ञानजन्या भ्रमः इति औपनिषदं मतं भ्रान्तिः तस्मात् औपनिषदं मतं प्रामाणिकम् औपनिषदं मतम् एव प्रामाणिकं मतं भवति चैतन्ये अव्यभिचारिणि चित्स्वरूपे आत्मनि चित्स्वरूपे या आत्मबुद्धिरस्ति उपनिषत् प्रमाणजन्या सा एव प्रामाणिकी बुद्धिः अन्याः सर्वा अपि बुद्धयः तद्विपरीताः सर्वा अपि बुद्धयः अप्रामाणिकाः भवन्ति इति सिद्धम् इत्येतत् सिद्धम् इति प्रथमः श्लोकः प्रथमस्य श्लोकस्य व्याख्यानं समाप्तम् इदानीं द्वितीयः श्लोकः प्रथमतः श्लोकं पठामः न वर्णा न वर्णाश्रमाचारधर्मा न मेधारणाध्यानयोगादयोऽपि अनात्माश्रयाहं ममाध्यासहानात् तदेको वशिष्ठः शिवः केवलोऽहम् अस्य श्लोकस्य सम्बन्धव्याख्यानं वर्तते तत्र पूर्वपक्षी आक्षेपं जनयति तस्य आक्षेपस्य उत्तरत्वेन अयं श्लोकः प्रस्तूयते पठामः स्यादेतत् आत्मनो निर्धर्मकत्वे प्रमात्रादिव्यवहारस्य अध्यासमूलत्वेन ब्राह्मणो यजेत इत्येवमादीनां शास्त्राणाम् अप्रामाण्यप्रसङ्गः अकर्तुः अभोक्तुश्च आत्मनः प्रवृत्त्यनुपपत्तेः स्यादेतत् इत्युक्ते यत् सिद्धान्तिना उक्तं तत् स्यात् स्यादुक्ते इत्युक्ते तत् सम्यक् इत्यर्थः न तत् साधु इत्यर्थः न तिष्ठतु तत्र वयं भूयोपि आक्षेपं न कुर्मः किन्तु
सिद्धान्तिनः विषये अन्यम् आक्षेपं जनयामः सः आक्षेपः तिष्ठतु, तस्य समाधानमपि तिष्ठतु। इदानीम् अस्माभिः अन्यः आक्षेपः उत्पाद्यते इत्यभिप्रायः स्यादेतत्। आत्मनो निर्धर्मकत्वे, यदि आत्मा निर्धर्मकः, आत्मनि कर्तृत्वादयः धर्माः न सन्ति इति चेत् प्रमात्रादिव्यवहारस्य अध्यासमूलत्वेन प्रमात्रादिव्यवहाराः अध्यासमूलाः एतत् सिद्धान्तिना उक्तम्। एवं चेत् ब्राह्मणो यजेत इत्येवमादीनां शास्त्राणाम् अप्रामाण्य प्रसंगः। ब्राह्मणो यजेत एवं कर्मकाण्डे विधयः सन्ति। ब्राह्मणो यजेत, ब्राह्मणेन अयं यज्ञः कर्तव्यः, क्षत्रियेण अयं यज्ञः कर्तव्यः इति शास्त्राणाम् अप्रामाण्य प्रसंगः। कुतः अप्रामाण्यम्? आत्मनः कर्तृत्वम् एव नास्ति। यदि आत्मनि कर्तृत्वम् एव नास्ति तर्हि कस्यचित् कर्मस्य विधिरपि प्रामाणिको न भवितुमर्हति। कर्ता एव नास्ति इति चेत् कस्य कृते कं विदध्यात् शास्त्रम्, कस्य कृते कर्म विदध्यात् शास्त्रम्। तस्मात् शास्त्रे श्रूयमाणानां विधीनां प्रामाण्यम् एव नष्टं भवति। शास्त्राणाम् अप्रामाण्य प्रसंगः। कुतः अप्रामाण्यम् इत्येतदुच्यते? अकर्तुः अभोक्तुश्च आत्मनः प्रवृत्त्यनुपपत्तेः। आत्मा अकर्ता अभोक्ता च, तस्य अकर्तुः अभोक्तुः आत्मनः प्रवृत्तिरेव न उपपद्यते। कर्ता अपि नास्ति, भोक्ता अपि नास्ति, वास्तवः कर्ता अपि नास्ति, वास्तवः भोक्ता अपि नास्ति इति चेत् किंचित् कर्तव्यं विदधत् शास्त्रम् अप्रमाणं भवति। वेदाप्रामाण्ये च कुतो ब्रह्मसिद्धिरपि। यदि वेदस्य एकस्य भागस्य अप्रामाण्यं स्वीक्रियते तर्हि सर्वोऽपि वेदः अप्रमाणः इति स्वीकार्यो भवति। अन्यथा अर्धजरतीयन्यायः आपतति। अर्धजरतीयन्यायः वा अर्धाण्डन्यायः वा आपतति। यदि अस्माभिः प्रामाण्यम् अभ्युपेयं तर्हि सर्वस्यैव वेदस्य प्रामाण्यम् अभ्युपेयं भवति। वेदस्य एकः भागः प्रमाणम् अपरः भागः अप्रमाणम् इति स्वीकर्तुं न शक्यते।
यदि प्रमाणं तर्हि सर्वोऽपि वेदः प्रमाणम् इति स्वीकार्यम्। तस्मात् यदि वेदे श्रूयमाणाः कर्मविधयः अप्रमाणानि भवन्ति तर्हि वेदान्तस्यापि अप्रामाण्यं स्यात्। वेदत्वात् वेदवाक्यत्वात् तस्यापि अप्रामाण्यं स्वीकार्यं भवति। यदि वेदान्तवाक्यानि अप्रमाणानि तर्हि तैः प्रतिपाद्यमानस्य ब्रह्मणः अपि अप्रामाण्यं स्यात्। वेदाप्रामाण्ये च कुतो ब्रह्मसिद्धिः अपि। वेदस्य अप्रामाण्यं चेत् ब्रह्मणः अपि सिद्धिर्न भवति। कुतः? तस्य तन्मात्रगम्यत्वात् शास्त्रयोनित्वादिति न्यायात्। शास्त्रयोनित्वात् इति सूत्रं वर्तते। तत्र किमुक्तं, किं निश्चितम् इति चेत् शास्त्रम् एव योनिः प्रमाणं यत्र तस्य भावः नाम शास्त्रैकसमधिगम्यत्वं। ब्रह्मणः शास्त्रैकसमधिगम्यत्वं तस्मिन् सूत्रे निश्चितम्। शास्त्रं विना ब्रह्मसिद्ध्यर्थं ब्रह्मावगतौ अन्यत् प्रमाणं नास्ति इति शास्त्रयोनित्वात् इति अधिकरणे विचार्य निश्चितं भवति। तस्मात् यदि वेदानाम् अप्रामाण्यं तर्हि ब्रह्मावगतौ अन्यत् किमपि प्रमाणं नास्ति। तस्मात् ब्रह्मसिद्धिरपि न स्यात्। तथा च वेदप्रामाण्यार्थं प्रमातृत्वादिव्यवहारस्य सत्यत्वम् अभ्युपेयम् इत्याशङ्क्य। तथा च तस्मात् एतद्दोषपरिहारार्थं सिद्धान्तिना अपि वेदप्रामाण्यार्थं वेदस्य प्रामाण्यसिद्ध्यर्थं प्रमातृत्वादिव्यवहारस्य सत्यत्वम् अभ्युपेयम्। प्रमातृत्वादिव्यवहारः सत्यः इति सिद्धान्तिना अभ्युपेयं भवति। अन्यथा वेदाप्रामाण्यरूपः दोषः आपतति इत्याशङ्क्य इति पूर्वपक्षिणः आशंका, पूर्वपक्षिणः आक्षेपः। तस्य समाधानत्वेन सिद्धान्ती पृच्छति, किं तत्त्वज्ञानात् पूर्वम् अप्रामाण्यम् आपाद्यते ऊर्ध्वं वा? सिद्धान्ती पूर्वपक्षिणं पृच्छति, त्वया वेदानाम् अप्रामाण्यम् आपाद्यते, यत् वेदानाम् अप्रामाण्यम् आपाद्यते तत् तत्त्वज्ञानात् पूर्वं वा तत्त्वज्ञानात् ऊर्ध्वं वा इति विकल्पेन सिद्धान्ती पृच्छति। तत्र आद्ये सर्वेषां प्रमाणानाम् अविद्यावद्विषयत्वेन तादृशानां बाधाभावात् निष्प्रत्यूहं प्रामाण्यम्। आद्ये सति नाम आद्ये पक्षे स्वीकृते सति यदि पूर्वपक्षी वदति तत्त्वज्ञानात् पूर्वम् अप्रामाण्यम् इति, तर्हि अस्माकं तथा तु न भवत्येव। तत्त्वज्ञानात् पूर्वं
शास्त्राणाम् अप्रामाण्यम् अस्माभिः नोच्यते। तादृशी आपत्तिरेव नास्ति। तत्र आद्ये नाम तत्त्वज्ञानात् पूर्वं सर्वेषां प्रमाणानाम् अविद्यावद्विषयत्वेन सर्वाणि प्रमाणानि अविद्यावद्विषयाणि भवन्ति। यावत्पर्यन्तम् अविद्या वर्तते तावत्पर्यन्तम् एव सर्वेषां प्रमाणानां प्रामाण्यम् अस्ति इत्येतद् अस्माभिः अङ्गीक्रियते। तस्मात् तद्दशायां नाम अविद्यादशायां बाधाभावात् अविद्यादशायां प्रामाण्यस्य बाधो न भवति। तस्मात् निष्प्रत्यूहं प्रामाण्यं सर्वेषां प्रमाणानां प्रामाण्यं निष्प्रत्यूहं नाम निर्विघ्नम् इत्यर्थः। तत्त्वज्ञानात् पूर्वं सर्वेषां प्रमाणानां प्रामाण्यं वर्तते एव। कुतः? तत्त्वज्ञानात् पूर्वं तु सर्वत्रापि सत्यत्वबुद्धिः अस्ति। प्रमातरि कर्तरि सत्यत्वबुद्धिरस्ति। तस्मात् तत्त्वज्ञानात् पूर्वम् अप्रामाण्यम् इति पूर्वपक्षिणा वक्तुं न शक्यते। द्वितीये तु इष्टापत्तिः एव। यदि पूर्वपक्षिणा द्वितीयम् उच्यते, द्वितीयः पक्षः कः? तत्त्वज्ञानात् ऊर्ध्वम् अप्रामाण्यं प्रसज्येत इति यदि पूर्वपक्षिणा उच्यते, तर्हि तु अस्माकम् इष्टापत्तिः इत्युक्ते तत्तु अस्माकम् इष्टमेव। तत्त्वज्ञानात् ऊर्ध्वं सर्वेषां प्रमाणानाम् अप्रामाण्यम् अस्माकम् इष्टमेव। द्वितीये तु इष्टापत्तिरेव इत्याह एतत् श्लोकेन उच्यते। अग्रे पश्यामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः।